पत्नीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिनः व्याधिनी नमो व्रातेभ्यो व्रातपतिभ्यश्च नमो नमो गणेभ्यो गणपते च नमो हस्वाय च वामनाय च नमो बृहते नमो उग्राय च भीमाय च नमो अग्रे नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः निर्हतेभ्यो नमः आमीवत्मनापुरौ गुडानो रुद्रोतनो रक्षा च नो अधिजदेव प्रोक्यथा च नः शर्म यच्छद्विपरुहास्य हेतर्वृणक्त्वपरिद्वेषस्य दुर्मतिरकाय ये भूतानामधिपतयो विश्वेनां विष्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूयानाम् अपोयाचामि भेषजो चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत् पश्येम शरदस्य कन्याश्च ये तस्मात् पूर्वाय देवेभ्यो जातः चन्द्रां हिरण्मयीं लक्ष्मीं जातवे नमः वं हविषे नमः वं यज्ञमाजाय नमः वं सोमाय नमः वं पंचवक्राय नमः वं सदाशिवाय नमः वं विश्वेश्वराय नमः वं वीर चामराभ्यां विजयामि नृत्यन्दर्हजामि गीतमाश्राभयामि आन्दोलनाप्नोति सर्वं जयति सम्भ्राजन्त विराजन्त वेष्टिर्याजन